श्रीकृष्णस्तवनं केशव केशवतुल्यानस्वै विमुखाः स्वलामलाकाराः भक्तास्तव सक्ताः स्तवनतिपूजासु प्रभो न के धन्याः माधव साधव एव त्वयशसि तरतान् दुर्जना मलिनाः हंसा इव नो दृष्टा मौक्तिक कवलाराता बकाः काकाः यत्यादृकत भगवन्नत्यादरतस्त्वमुपगताचरणं नत्या सकृदपि कृतया सत्यानन्दप्रभो भवसि सद्यः यस्साधु गीतया त्वं कीर्त्या निजयापि देव मुदमेषि तत्तां तव प्रियार्थं गातुमहं प्रेमतः प्रवृत्तोऽस्मि दत्त्वा विषमपरिमितं लब्धं त्वत्तोऽमृतं नु पूतनयाद वृत्तस्त्वं कीर्त्या तत एव नित्यनूतनया यः सति साधुः सतता न यथा सति साधुरीड्य एष सतां सदसि कथयन्ति कवयः पापोद्भृतिमेव विस्मरन्ति न ताम् अयि के त्वयि केशव न हि विनता तनूजवाः जनाः कंसारे पीते ते यशसि न च प्रुमर्तमिताः अजगरमजगरनिधिमरिमत्युग्रं प्रस्थसारमशिषु वरसम् अकरोरमृतनिधिं किं न करो दाता जनायते सुह्यदे अमुना यमुनामिव मे मतिमपदोषां पदा कदा कर्ता वदभो मदभोगिमतन पृच्छामि यतस्त्वमादृतो यशसि कुरु वर इव पतिते मयि शरतल्प इव देव संसारे करुणावरुणालय वरद गुरो मुकुन्द कंसारे जानन्नप्यहमहितैः प्रसभं विषयर्जनैः स धर्म इव क्रीडितुमलं प्रवृत्तस्त्वं दीनानां स एव बन्धुरसि कामादिभिरहितैर्मे मतिरुग्रैः कौरवैरिव प्रसभं धर्मस्य वधूरिव हान्यायाद्विवशीकृता त्वया रक्ष्या कंसाराते कीर्तिः कंसाराते जनं न पातुमलं वसुधाधाराद्य विभो न सुधाधारा क्षमावितुं रुग्नं न उपायनं प्रदातुं पृथक् प्रसूतित उपगतो भवता अवता सा दीनबन्धोकारी सुधामा पदं मुदामाशु कविना न विना व्रजति ख्यातिं बह्न्यपि यशः प्रभोर्जातु मुदितमतः कुरु मां कविमभिगीतकथा यथा सुखं गातुं पीतांशुक गीता शुककविना वाल्मीकिनेव रामस्य रसिकाः प्रियन्ति भवतः कीर्तिं देवाः सुधामि वाजस्रं साधुशुकेनैव पुनर्गीतानि यशंसि ते मयूरेण ख्यातिं प्रयान्तु लोके भोः के बद्धादरान नव्यरसे स्तोतु मनसमकरोः किल गल्ले स्पृष्ट्वा ध्रुवं धरतः तद्वन्मामादरतः कुरु नार्य निजनुतौ निपुणं नृतिकृतिकृताधरस्त्वं सदसि सतां श्रुतमिति श्रुतिज्ञानां त्वं तेन ते नमजनमन्दारं प्रार्थये नमन्नघ्रिं ननु तेन नुतेरधिकं मतमन्यद्यति तदिष्टमेव तव वितरम्बरमध्याश्रितहित स्वरञ्जित जगत्स्ववंशेन स्तुत्वास्तु त्वामयमिह संसारे भोः प्रभो जनो धन्यः याचेयतस्त्वमिच्छां पूरयसि सुखं वदान्य मूर्धन्यः येनातिकामपूर्तिः क्रियते बलु झटिति पारिजातन स मया कथं नु रमया पूजितमपहाय ते पदं सेव्यः भवदाश्रितैः सह लभ्यस्त्वं तु न जात्वपि तदाश्रितैर्भगवन् भामाद्वारि स सततं न भवान् स्थित इन्द्र मदिरान्तरपि तं जडमविवेकिनमघम स्वाधीनं समाश्रयिष्यति कः त्वां प्रभुमपास्य सर्वगमादिकविं करुणमखिल कामकरम् अन्तर्बहिरपि कठिनश्चित्
तामनिरूपक एव कल्वेषः कामदुगपि पशुरशुभं भवतोऽन्यन्नाथ सर्वमस्माकं ब्रह्मादयोऽपि देवाः कृच्छे त्वां देवदेवमुपयान्ति सगदा जगदाधार प्राजामृतपाणिमिवं गुरुं विषमां यः पुरदाहं चक्रे शक्रेण प्रार्थितः प्रभुः सपदि सोऽपि वृकव्यसनाकिस्किलविलयं गत एव रक्षितो भवात् भीतां स्नातुं दातुं वरमभिलषितं समस्तमर्तिभ्यः अनलसमनलसमं कलशलबलये त्वां वदन्ति सत्कवयः गजमं भुजन्तु शक्रान्नक्काच्च कायुधावता भवता दत्तमनुक्त्वाप्यभयं संसारग्राह पीडितेभ्यो नः नारायणे त्यजामिल आकृष्या पत्यमत्यपत्यमतिः त्वां प्राप पापनिलयः किल यः शतकल्पनिरय वासार्हः त्वामहमनिशं कलये कलये यहत् साध्वसोऽसि त्वं प्रणतेर्यत्र अवमा अव मामित्यानतं दयालुमने एकस्त्वमेव शाश्वत आसे सुखमब्जनाभ यदनल्पे कल्पे किल लोकानां भो भगवन् भोगि भोगमयतल्पे नातकतङ्कारं ते महिमान मगाध मिम महो ब्रूमः यत्त्वत्तत्त्वविचारे चाद्यास्ते प्रभुरच जल भूम्रः गोप्या कोप्याप्यस्ते पांसुलयापि प्रसाद ईश्वरतः सत्याप्यत्यादृतया न मयाद उच्यतेऽप्यखिलैः बद्धोऽस्युलूकले त्वं गोप्या हन्त व्रजे स दाम्ना यं ज्ञातुं कवयो न वयोगतमपि पश्यन्ति खलु सदा नायम् अवतारातिभ्यो जगतवतारादेव ये गृहीतास्ते माधुरतः साधुरतः कोऽपि न तेष्वहतु सुहृता बहवः इह गोकुलं व्रतं ते शिशवोऽप्य सवः कुमारिकाः श्रुतयः गोपा गुरवः परमेश्वर किं बहु नारयः प्रियतातिथयः मातुरमवतारामिमं मन्ये किल कामकरुपतरुमेव वस्तु सकलमेकरसि कर्तुं द्रुतमस्ति जगति न रुमेव भुक्तं सह पशुपशिशुभिरक्तं कृतमेव गोपवामदृशां मुक्तं चाष्टु वियोगे युक्तं भगवत्यदः किमात्मरते भक्तानां पुरतस्वां नर्सयतीर्थं स्वभक्तवत्सलता न व्यापूतो भवानिव कोऽपि कुटुम्बी क्वचित् कुटुम्बे स्वे पार्थ सहायस्य न ते का वा रीतिः कुटुम्बिरीतिरिव दूतत्वं सूतत्वं व्रजतो नृतेन चापि पता सक्तं सपत्रमतनं भक्तं भजता किरीटिनं पार्थं व्यक्तं निजमाहितत्वं व्यक्तं स्वीकृत्य साधुसारथ्यं सोढ्वाप्याया समरं गत्वा सुसंशयं प्राप्य लुब्धेनेव स्वार्थः पार्थः परिरक्षितस्त्वया व्यसने भङ्गे श्रीकान्तनवे शान्तनवे प्रकुपिते प्रतिज्ञायाः प्राप्तस्था न कम्पं त्वं पङ्कजनेत्र ह्यदि यथा सङ्ख्युः उपनिषदां सर्वस्वं मूर्तं श्रेयः सतां सत्वं वपुरापगेय समरे नादृता मिषु वीक्षतं न ते मित्रं श्रितमवतस्तव भीष्माद्रथ चक्रभृतः क्षतप्रतिज्ञभ्य अद्यापि सत्य स्कन्धैरप्युच्चैर्गीयते यशः सदसि भगवन्नूनं श्रितसमवनतोऽन्यदखिलमपि कर्म परिपालयन्यदेकलमर्जुनमसि सर्वथा सतामीड्यः भक्तं नक्तं दिवमपि कपिकेतुं नेतुमीप्सितां पदवीं किं न रक्षता कृतमुक्त किं कारितं न वान्यैस्ते धर्मो यदवदनृतं यदकाण्ठे दर्शनं जगाम रविः यदभज दिशु तल्पं
కురు కురురన్యద్యచ్చ తత్తవైవ మతం ధర్మదిశ్యోనుసరణేన రణేపి ధనుర్భృతాం గురోర్విజయః ధర్మస్య తు ధ్రువం సోషస్రస్యాపీతి న ఉపదిష్టమః యద్యత్కృతం త్వయేచ్చర జీవానామాశు తత్ సమృద్ధతయే శ్రుతవేచ్చయా నృమూర్త్యా శ్రీసఖ్యా శృణ్వతః సతాం ధృతయే భద్గోప్యా రాధికయా రాధి కయాదుసుతేన చాప్యంతః యత భవగదం పదం తే ధ్యాయంతి విముక్తి పదమపి న సంతః రాధా మాదయోరసి బాధా మాదాంని కామజా హత్వా సుప్తం గుప్తం సతమః పుంజే కుంజే స్మరంతి యత యస్త్వాం గోపీర్ భుక్త్వాపి విటైః కృత్వాపి న దస్యుభిః సమస్థేయం హ్యత్వాపి ధాతుకైస్త్వం జగతి గుణస్తేద్భుతః సమస్తేయం యాసాం స్వయా సుసాంచితమపహ్యతమేకాంతతోపి నవనీతం తాభిరబలాభిరపి వద మనసి హతే దేవ కిం న తవ నీతం రాధస్తన నిహితదృశం గలదమలస్తన్యబిందు వదనేందుం త్వాం ధ్యాయంత్యంతః శ్రీః సాధు సభా సాశ్రు సాత్మ కుస్సమపి త్వామధికదంబ మబలాపటు పటతాటశ్చరం విలిఖ్య యథా సత్యః ప్రత్యహమాత్మవత సంసిద్ధ్యై భజతి పతిమస్యః దీపమివ త్వాం స్నేహాదు భాసితరూపసంపదం గోప్యః అభజన్పత కింఖా ఇవ మరణభయమపాస్య రుచిరరుచిరుచయః మృత్స్రాశనాగసి విభో భీతాయా విశ్వదర్శనాత్ నాన్ మాతుః స్వస్మిన్ దుర్లభపుత్ర స్నేహ పాయాత్వమేవ బహుపీతః హా బతహంత పిబంతం త్వామమృతనిధిం ధృతం నిరస్య భువి యాతా మాతా బహుమత దుగ్ధా ముగ్ధాః ఖలు మియో జాత్యా దుగ్ధే ముగ్ధే కిమధికమంబ త్వం బత సువంచితాసీతి జ్ఞాపయితుమేవమేవ త్వం ఘోరస భాజనే కరోః కోపం గురుభిరపి గురువరేణ చ భవతా ఏ బోధితాః క్రతౌ గురవః హత కథం తేప్యందా బంధావహమేవ యైవృత్తం కర్మ ధన్యా మన్యామః ఇహ తా రామాః సంస్కృతోసి మామిస్త్వం అజ్ఞపతీనాం నౌకాః సత్యః సత్యః స్తుతిర్న మాహిమాసం శ్రీకరధృతో జడోపి ప్రాపయశో జగతి పర్వతః స తతం తద్దుర్దినమప్యభవత్ సాధుమతం పుణ్యపర్వతః సతతం కరుణామృతధన కరుణామృతవృష్ట్యా తే జితైవ సా వృష్టిః జడజాప్యదః పతంతి హేతు పంకస్య యాచకంపస్య గోవర్ధనధర తవ భుజవీక్షాక్షణ విస్మృతాత్మనా శ్రీనాం అపి కరశబ్దాబ్దాః శంపాః కంపాయ నాభవన్మనసః త్రాసేన సహోస్కాతః సుహృదాం సమముద్రుతో గవాం పుచ్చైః అవతారితః పునర్గిరిరింద్రమదవరేణ సాకమీశ్వర తే భూగోళభృద్భుజగ మను కుర్వన్ లీలయా ధృతాహార్యః ఉచ్చైర్బభౌ భుజస్తే ఛత్రస్య మహేంద్రనీలదండ ఇవ వపుషః కాంత్యా మేఘాస్తవ కరకారాశయః స్మితప్రభయా తరితోపి వాససా ఖలు పీతా భీతా భుజాద్ ధ్రువం వాతాః పర్వతధరేణ భవతా వనధరో లీలయాద్రిభిద్విజితः ఆస్తాం గిరిరపి హరిరపి జేతుమలం త్వం తృణేన కాలమపి గోత్రారేర్వజ్రభృతः కృద్వాద్విరిరేఖలోప్య పక్షోపి ప్రాప్తో జయం న భంగం సత్పురుషభుజాశ్రితో న కో విజయీ అమితాపరాధశమనం నమనం తవ పాదయోః సకృద్విహితం వ్యతిరేకోర్థాంతరన్యా సంచ కిం ద్రాగేంద్రాహూరీకర్తుమగమతోన్యదభూతం తీర్థం ఆగస్కృత్సు నమత్సు డాకురుషే త్వం క్షమాం వృషం కరుణః అపరాధినా చేత్ కిం కవచం తవ చండకాలభీతిజుషాం త్రాతో న
कस्तुर्ना द्विर्जीवस्ते स्वपदरेणुना धरतः कश्चरः संसारान्म शकाधिर्म मधुरवेणु नादरतः यश्चुम्बित स्वयानिशमीश्वर परमादृतेन वंशस्थं मन्ये रामादराद्वरमिह माधुर्यं सदा नवं शस्तं जगता सममनुभूतं माधुर्य चुम्बता त्वया यस्य सवरं श्रियो धरादिति वदता कविना श्रियः किमपराधं कास्ताः श्रियो न नीता वंशेन स्थानुभावममुना याः अन्यासां कैव कथा सुखविशुक स्तम्भमाह यमुनायाः येनो न केवलं तव वेणो रवमोहितो भुजङ्गोऽपि हिंसोऽपि देव बहुना किं स्रोतश्चारिजन्तुनि करोऽपि दुसदां सुमोहिता रवमधु पाययता च वेणुना सत्यः पितदे श्रुति शयभ्यां यासां मुखमीक्ष मंक्षु नामत्यः वंशो राकाजानेरं शोरपि तापनाशकरो मधुरः कोऽप्योद एष वहता गोप्यो दूरं ह्यता रसैर्येन भगदं जगदन्तर्बहिरस्तु सम्मुत्तव यशोमृतं पीत्वा इति भगवत्यपराधं विधिना खलु वत्स वत्स पान्हरता तदनु भक्तौर्ब्रूमो वयमद्भुतमेव हन्त मोहस्तं निन्ये वशमाकृष्य द्युमानिमिव निजं गृहं तमोहस्तं पित्रा गवां रसास्ते तव पुत्रेण तु स पालका वत्साः तच्चरितेन तु सकला गोपा गोप्यो वयं सुराश्च ह्यताः न कथं निद्यः कविभिः संस्थापयितुं पदे प्रशस्तेन यो मृतसागरफेनस्तेन मिह तथा न ते यशस्तेन कृच्छाद्यददित्यातं दुर्लभ मतुलैस्तपोव्रतैश्चीर्णैः प्राप्ता गोप्यो गावस्तच्च भूत्यं भियो जगन्मातुः यदो गोप्यो गावस्त्वामापुर पश्यमीश्वरं जगतः न गतः किंहोत्कर्षं विद्यपराधोऽपि नाकिनां न गतः अङ्गीकृता यदा ते गोगोपीनां जगद्गुरो सुतता मूर्तिर्न केवलं तव जाता सत्कीर्तिरपि जगत्सु तथा विधि पशु समदृशा गोपकरायत्त बन्धमोक्षण वसायितेन भगवन् दाम्यर्पितकन्दरेण तृणमशितं तेषां यत्स्वतनुभवा धनमहत्यतमीश सत्यपतिनापि तेषां तदनूनादिकमात्मधनं तेऽर्पितं सदीड्येन सवसंस्कृत हविषोऽपि प्रापितमुच्चैः पदं त्वया यवसं भवसन्तरेण चुरहं हन्त तृणेष्वपि तदा न तेष्वसं हा हन्त तं तमन्तर्भावयतोऽनुग्रहं भजे भवतः मम तदपात्रस्य मनः किं तां चिन्ता ब्रवीमि यां यातं वत्सीभूतं ब्रह्म ब्रह्म प्रमुखैर्महात्मभिः विचिन्त्यं त्वां गोपी गोपः पुपुषुः प्रेम्नान्तनौ च रोमाञ्चं स्वर्गाद् गुरु सस्यपदं सत्यपदां गुरुतरं च वैकुण्ठं वैकुण्ठादपि गुरुतममवनौ वृन्दावनं वनं मन्ये याः पूर्वं न क्वचिदपि कस्मैचिदपि प्रदर्शिताः प्रभुना अत्रैव पीतपटाः ता अटता नटता त्वया कलाः सकला यौ कमला वक्षस्यापि वक्षोजस्पर्श भूरिरक्ततलौ तौ तौ बृन्दावनभुवि चक्रमणं चक्रतुश्चिरं चरणौ बृन्दावनेऽनुभूतं गोपैर्गोपीभिरपि च यद्गोभिः तन्नन्दनेऽपि च न सुरनैर्नानन्दवनेऽपि पण्डितैः शर्म चरणसरोजर जोभिर्देव सरिस्कति पयैः पुरा प्राप्तैः महिमानमियान्तमिता बृन्दावनभूः किमिङ्किता पदकैः तृणगुल्म व्रतति द्रुमदृषदो बृन्दावनेत्र धूलिरपि सर्वं तीर्थशताधिकमीश्वर तीर्थाग्निनां कृतं भवता भोः कतमो लोकतमो बाह्यं हर्तुं चमोन्य आदित्यात् तेजस्वी पूज्यपादात् आन्तारमपि लोकबन्धु तस्त्वत्तः कुम्भ
भुवाम्बोधिरिव स्वेन निरुपमेन तेजसा यशसा शौरिभुवा भवता द्रागप्ययमप्ययमलं भवो नीतः गोपोऽपि पण्डितानां सर्वेषां सम्मतः सदानन्दः यत्तैरलब्धगन्ध स्वमपि तदङ्कं गतः सदानन्दः जगति यशोदानन्दौ धन्यौ शिशुना त्वया जगद्गुरुना उक्तावालिश्य गले यौ शतकृत्वस्त्वयाम्ब तातेति वृद्धैर्मन्यैर्नो मैत्री भवतैव गोपशिशुनास्तां वृद्धसखा यामाप्तस्वत्तो मुदमाश्वपीह पिशुनास्तां यमभृतमुचो वरं निजकिसल यतोमस्तदेवविटपीं तं घोषयोऽपि दधरं विटेन भवता पीतं धन्यं किं घोषयोऽपि दधरं धन्यं ब्रूमो न देव विटपीतं द्रावद्रवतिः दीहि श्रुतेते यशसि यथा नस्तथा न वेदान्ते लब्धरतिः स्वपिति भुवि न पल्यङ्के पीतरा न वेदान्ते त्वां सगुणं ब्रह्मवयं निर्गुणमपि नाथ संश्रिताः कवयः रुचिवैचित्र्यादेकलङ्कृतिमिव हेम केवलमिवान्ये कैवल्यं पदमाप्ता ये भक्ता ये च विद्विषस्तवते तेन श्रिता वयं त्वां ब्रूमो भगवन् प्रभो नमो भवते सकलं स्ववयः कवयस्तव यत्र वयस्य ममृतकरमहसः सुयशः काले देशे व्यवहारे तनयन्ति तत्रैव सरसि सरोजमिव त्वयि हृदयमिदं नः सुजीवने वसतु तत्र श्रीरिव भक्तिश्चत्रापि परन्तु मात्र सेवचला गीत्या मृगैव कुशलैः कामी प्रभुरिव सुरूपयार्पितया भक्त्या भागवतैस्त्वं भगवन् बहुभिर्वशीकृतोऽस्याशु हस्रस्तं कस्य कवेः कालाच्युतरत्नसानुकम्पस्य तव संश्रयेऽग्रपादौ श्रितचिन्तारत्नसानुकम्पस्य इति श्रीरामनन्दनमयूरविरचितं श्रीकृष्णस्तवनं सम्पूर्णम्।